का अनुच्चारयति? अहं करोमि। एवम्। अथ चतुर्थोऽध्यायः तृतीयः पादः। अथ चतुर्थोऽध्यायः तृतीयः पादः। अथ चतुर्थोऽध्यायः तृतीयः पादः। सम्भूते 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 कोशाढ्यै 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 कालात् साधु पुष्प्यत्पच्यमानेषु कालात् साधु पुष्प्यत्पच्यमानेषु कालात् साधु पुष्प्यत्पच्यमानेषु उक्ते च उक्ते च उक्ते च आश्वयुज्यावुञ् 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 ग्रीष्मवसन्तादन्यतरस्याम् ग्रीष्मवसन्तादन्यतरस्यां ग्रीष्मवसन्तादन्यतरस्यां देयमृणे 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 कलाप्यश्वत्थयवबुसाद्वुन् कलाप्यश्वत्थ कलाप्यश्वत्थयवबुसाध्वन् कलाप्यश्वत्थवबुसाध्वन् कलाप्यश्वत्थयवबुसाद्वुन् कलाप्यश्वत्थयवबुसाध्वन् कलाप्यश्वत्थयवबुसाध्वन् ग्रीष्मावरसमाद्वुञ् ग्रीष्म ग्रीष्मावरसमाध्वि ग्रीष्माद्वरसमाध्वि ग्रीष्मावरसमाद्वुञ् ग्रीष्मावरसमाध्वि ग्रीष्मावरसमाध्वि संवत्सराग्रहायणीभ्याम् संवत्सराग्रहायणीभ्यां संवत्सराग्रहायणीभ्यां ठञ् च ठञ् च ठञ् च संवत्सराग्रहायणीभ्याम् ठञ् च संवत्सराग्रहायणीभ्यां ठञ् च संवत्सराग्रहायणीभ्यां ठञ् च व्याहरति मृगः व्याहरति मृगः व्याहरति मृगः तदस्य सोढम् तदस्य सोढम् तदस्य सोढम् तत्र भवः तत्र भवः तत्र भवः दिगादिभ्यो यत् दिगादिभ्यो यत् शरीरावयवाच्च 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 धृतिकुक्षिकलशि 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 वस्त्यस्त्यहेर्ढञ् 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 ग्रीवाभ्योऽञ्च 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 गम्भीरान्यः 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 अव्ययीभावाच्च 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 अन्तःपूर्वपदार्थञ् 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 ग्रामात् पर्यनुपूर्वात् ग्रामात् पर्यनुपूर्वात् ग्रामात् पर्यनुपूर्वात् जिह्वामूलाङ्गुलेष्ठः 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 वर्गान्ताच्च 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 अशब्दे यत्खावन्यतरस्याम् अशब्दे यत्खावन्यतरस्याम् अशब्दे यत्खावन्यतरस्याम्
कर्णललाटात् कनलङ्कारे कर्णललाटात् कनलङ्कारे कर्णललाटात् कनलङ्कारे तस्य व्याख्यान इति च व्याख्यातव्यनाम्नः तस्य व्याख्यान इति च व्याख्यातव्यनाम्नः तस्य व्याख्यान इति च व्याख्यातव्यनाम्नः बह्वचोन्तोदात्ताठञ् बह्वचोन्तोदात्ताठञ् क्रतुयज्ञेभ्यश्च क्रतुयज्ञेभ्यश्च अध्यायेष्वे वर्षेः अध्यायेष्वे वर्षेः पौरोडाशपुरोडाशाधिष्ठन् पौरोडाशपुरोडाशाधिष्ठन् छन्दसो यदणौ छन्दसो यदणौ द्व्यजृद्ब्राह्मणर्क् द्व्यजृद्ब्राह्मणर्क् प्रथमाध्वरपुरश्चरण प्रथमाध्वरपुरश्चरण नामाख्याताठक् नामाख्याताठक् अनृगयनादिभ्यः अनृगयनादिभ्यः तत आगतः ठगायस्थानेभ्यः ठगायस्थानेभ्यः शुण्डिकादिभ्योऽण् विद्यायोनिसम्बन्धेभ्यो वै ऋतष्ठञ् पितुर्यच्च गोत्रादङ्कवत् यः कोऽपि पारायणं कर्तुम् इच्छति अवश्यं कर्तुमर्हति स्वात्मानम् अन्म्यूट् कृत्वा। नमस्ते। अहं द्वितीयाध्यायस्य द्वितीयपादे 41 to 62 हाँ प्रारम्भं करोमि वा? आम्। सर्वयोर्दारिसहोः सर्वकूलाभ्रकरीशेषु कषः मेघर्तिभयेषु क्रियः क्षेमप्रियमद्रेण च आशिते भुवः करणभावयोः संज्ञायां भृतृवृजदारिसहितपिदमः गमश्च अन्ताद्यन्ताध्वदूरपार सर्वानन्तेषुडः अन्तात्यन्ताध्व अन्तात्यन्ताध्वदूरपार सर्वानन्तेषुडः आशिषिहनः अपेक्लेशतमसोः कुमारशीर्षयोर्निनिः लक्षणे जायापत्योऽष्टक अमनुष्यकर्तृके च शक्तौ हस्तिकपाटयोः पाणिघटाढघौशिल्पिनि आढ्यसुभगस्थूलपरितनग्नान्धप्रियेषु व्यर्थेष्वक्षोक्रियः करणेऽख्युन् कर्तरिभुवः खिष्णुच्छुकयौ स्पृशोऽनुदके क्विन् उद्विग्धदृक्सृग्दिकुष्णिजिकृञ्चाञ्च
ऋत्विग् दधृक् स्रग्दिगुष्णिगन् ऋत्विग् दधृक् स्रग्दिगुष्णिगञ्चु युजिकृञ्चाञ्च चिदादिषु दृशो नालोचने कैच Can you please repeat the 59 sutra? Okay. ऋत्विग्दधृक्स्रग्दिगुष्णिगञ्चुयजिकृञ्चाञ्च चिदादिषु दृशो नालोचने कैच तत्सुद्विषद्रुहदुहयुध युज भिदभिदच्छिदजिनी राजामुपसर्गे पिक्विप वजोन्विः छन्दसि सहः वहश्च कव्यपुरीशपुरीशेषु न्युट अव्येनन्तः पादम् Done. Okay, thank you. Bagni, I wanted to tell Huh. third Pada from 61 to 80. Third pada. Third Adhyaya, first Pada. First pada. Okay, just a minute. दीपजन बुध पूरी ताई प्यायी भ्योन्य तरस्याम अचः कर्म कर्तरी दुहश्च न रुधः तपोनुतापेच चिन्भाव कर्मणोः सार्वधातुकेयक कर्तरिषप दिवादिभ्यश्यन् वा भ्राश भ्लाश भ्रमु क्रमु क्लमु त्रसि त्रुटि लशः यशोनुपसर्गात् सम्यसश्च स्वादिभ्यश्नुः श्रुवश्रुच अक्षोन्यतरस्यां तनूकरणे तक्षः तुदादिभ्यश्शः रुधादिभ्यश्नं तनादिकृम्य उः तनादिक्रैभ्य उः बहिनी तनादिक्रैभ्य उः तनादिकृम्य उः धुन्विकृम्यो रच क्रियादिभ्यश्ना. धन्यवादः भगिनी. Thank you. Anyone else? I would like to check. Which pada, sir? Chaturtha Adhyaya, this third pada. Okay. First 1 to 21. युष्मदस्मदोरन्यतरस्यां कैच तस्मिन् अणिच युष्माकास्माकौ तव कममकावेकवचने अर्धाद्यत् परावराधमोत्तमपूर्वाच्च दिक्पूर्वपदाट्टञ्च ग्रामजनपदैकदेश दङ्टयौ मध्यान्मः साम्प्रतिके द्वीपादनुसमुद्रयै कालाट्टै श्राद्धे शरदः विभाषारोगातपयोः निशाप्रदोषाभ्यां च श्वसस्तुच्च सन्धिवेलाधृतु नक्षत्रेभ्योण सन्धिवेलाद्युरुतु नक्षत्रेभ्योण सन्धिवेलाधृतु नक्षत्रेभ्योण धृतु दकार यकार and ऋकार सन्धिवेलाद्युरुतु नक्षत्रेभ्योण ऋतु नक्षत्रेभ्योण प्रावृष हेन्यः वर्षाभ्यष्टक छन्दसि फै वसन्ताश्च हेमन्ताश्च. अन्या का वक्तुम् इच्छति अथवा कः वा वक्तुम् इच्छति अवश्यं वक्तुम् अर्हति. अहं वदामि वा? आम्. कः पादः? प्रथमोऽध्यायः तृतीयः पादः. तृतीयः वा द्वितीयः वा? तृतीयः वा?
भूवादयो धातवः उपदेशे जनुनासिकैत हलन्त्यं न विभक्तौ तुष्णाः आदिर्निटुणवः शप्रत्ययस्य चुटु लशक्वतद्धिते तस्य लोपः यथा सङ्ख्यमणुदोषः समाना त्वरितेनाचिकारः अनुदात्तङ्गित आत्मनेपदं भावकर्मणोः कर्तरि कर्म व्यतिहारे हिंसार्थेभ्यः इतरेतराण्योन्यापपदाच्च नेर्भुषः परिव्यवेभ्यः क्रियः व्यपराभ्याञ्जेः आमोदोनास्य विहरणे क्रीडोऽणुसम्परिभ्यश्च समवप्रविभ्यस्थः प्रकाशनस्थेयाभ्यजोश्च उदोनोऽर्थकर्मणि उपान्मन्त्रकरणे अकर्मकाच्च उद्यभ्यान्तपः आमोयमहनः समोगं यच्छस्वरत्यर्तिस्वविदिभ्यः निसमुपविभ्यो वः स्पर्धायामानः कन्थनावक्षेपणसेवनसाहवित्यप्रतियत्तप्रकथनापयामे अथ प्रसाणे ते शब्दकर्मणः अकर्मकाच्च सम्माननात्सञ्जनाचार्यकरणज्ञानविषविगणनव्ययः कर्तृस्थे च शरीरे कर्मणि वृत्तिसर्गदायने सुक्रमः उपपराभ्याम् आनोद्वमने वेत्पादभिरणे प्रोपाभ्यां समर्थाभ्याम् अनुपसर्गाद्वा अपन्नवेज्ञः अकर्मकाच्च सम्प्रतिभ्यामणाध्याने भाषणोपसम्भाषाज्ञाय नैमत्यपमन्त्रणे शोधः यक्तवाचां समुच्चारणे अनारकर्मकात् भाषा विप्रलापे अवाद्रा समप्रतिज्ञाने उदश्चरसकर्मकात् समस्तृतीयायुक्तात् दानश्च सासे चेच्चतुर्थ्यर्थे उपाद्यमस्वकरणे न्यासृस्मृदृशांसनः ज्ञानार्थः प्रत्याङ्भ्यां स्वः स्वदे स्थितः म्रियतेर्लिङ्लिङ्गाश्च तावदेव। अन्ये के सन्ति? अन्ये केऽपि वक्तुम् इच्छन्ति वा? अन्तिमः अवकाशः, इतोपि एकः एव निमेषः वर्तते।